श्री कार्तवीर्यार्जुन द्वादशनामस्तोत्र। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान्, तस्य स्मरणमात्रेण गतं नष्ट च लभ्यते। कार्तवीर्यः खलद्वेषी कृतवीर्यसुतो बलिः, सहस्रबाहुशत्रुघ्नो रक्तवासा धनुर्धरः। रक्तगन्धो रक्तमाल्यो राजा स्कर्तुरभीष्टदः, द्वादशैतानि नामानि कार्तवीर्यस्य यः पठेत्। सम्पदस्तत्र जायन्ते जनस्तत्र वंशं गतः, आनयत्याशु दूरस्थं क्षेमलाभयुतं प्रियम्। सहस्रबाहुं महितं सशरं सचापं, रक्ताम्बरं विविधरक्तकिरीटभूषं, चोरादिदुष्टभयनाशनमिष्टदं तं ध्यायेन्महाबलविजृम्भितकार्तवीर्यम्। यस्य स्मरणमात्रेण सर्वदुःखक्षये भवेत्, यन्नामानि महावीर्यश्च अर्जुनः कृतवीर्यवान्। हैहयाधिपते स्तोत्रं सहस्रावृत्तिकारितं, वाञ्छितार्थप्रदं नॄणां स्वराज्यं सुकृतं यदि। इति श्री कार्तवीर्यार्जुन द्वादशनामस्तोत्र सम्पूर्णम्।